अन्यजविदैर्भोगे प्रधानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृत्स चरिते श्रुते श्रुतं हरति पापानि दहारोग्रं वैच्छति रक्षाङ्गरति भूतेभ्यो जन्मनां कीर्तनं मम युद्धे चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् हृदे वैरिकृतं भयं पुंसा न जायते युष्माभिस्तयते याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वा वेदावाग्निभिर्वाहृतः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहाव्याघ्रानुवयातो वा वने वा वनहस्तिभिः राज्ञा वृद्धेन चाज्ञब्दो वद्यो बन्धो गदेव आघर्णितो वा तेन स्थितः पोते महार्णवे पतस्तु च विशस्त्रेषु सङ्ग्रामे भृषधारणे सर्वबाधासु घोरासु वेदनाभ्यदितो विवा स्मरन् ममेदच्चरितं नरमुच्येत सङ्कटात् मम प्रभावात् सिंहाज्यादस्य वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषुर्वाच युक्त्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरन्तकाः साध्विकारान् यथा पुरा यज्ञभागा भुजः सर्वे चक्रविर्निहतारयः दैत्या सदेव्या निहते शुम्भे देव रिपौ युधि जगद्विध्वंसिने तस्मिन् महाग्रहविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमायुः एवं भगवती देवी सा नित्या विपुनः पुनः सम्भूया कुरुते भूपा जगतः परिपालनं तये तन्मोह्यते विश्वं स एव विश्वं प्रसूयते सा याचिता च विज्ञानं दुष्टा बुद्धिं प्रयच्छति व्याप्तं तये तत्सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मी वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तदा ददादिवित्तं पुत्रांश्चामतिं धर्मे गतिं शुभाम्। ओं जय श्री मार्कण्डेय पुराणे देवी महात्म्ये 12। ऋषुवाच एतत्येकदिदं भूपदेवी महात्यमुत्तमम् एवं प्रभावसा देवी ययेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामो वैहि महाराज शरणं परमेश्वरीम् आराधता चैव नृणां भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इतदस्य वचः श्रुत्वा सुरथाः नराधिपः प्रणिपत्य महाभागं ऋषिं संसितव्रतं निर्विण्णवतुमत्मेन राज्यापहरणेन च जगामदज्य सपदे स च वैश्यो महामुने सन्दर्शनार्थमम्बाय नदीवल्लसंस्थितः स च वैश्यस्तपस्ते वे देवेषुक्तं वरञ्जवन् तौ तस्मिन् बुल्ले देव्याः कृत्वा मूर्तिं महीमयीम् अर्हणं जगृतस्तस्य पुष्पधूपाग्निदर्पणैः निराहारो यथाहारो तन्मनस्को समाहितो दौस्तवलिञ्जयो निजगात्रदुरक्षितम् एवं समाराधयतोऽस्तिभिर्वर्षैर्यदात्मनोः परिदुष्टा जगद्धात्रे प्रत्यक्षं प्राहचण्डिका देव्योवाच यत्प्राध्यते त्वया भूपा त्वया च कुलनन्दन मत्तस्तत्प्राप्यतं सर्वं परिदुष्टा ददामि तत् मार्कण्डेय उवाच ततो वव्रेरूपो राज्यमभ्रिवमविभ्रंस्य च जन्मनि अत्रैव च निधनराजो हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञसङ्गविच्छितिकारकम् देव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपोनस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेव विवस्वतः सावर्णिको नाम मनुर्भवान् भविष्यति वैश्यवर्य त्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छाव संसिध्ये तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथा विरचितं वरं बभूवान्तर्हिता सद्यो भक्त्याताभ्यामभीष्टुता एवं देव्या वरं लब्ध्वा सुरथक्षत्रियर्षभः सूर्याज्जन्मसमासाद्या सावर्णिर्भविता मनुः एवं देव्या वरं लब्ध्वा सुरथक्षत्रियर्षभः सूर्याज्जन्मसमासाद्या सावर्णिर्भविता मनुः क्लीं ओं जय श्री मार्कण्डेय पुराणे देवी महात्म्ये 13। जय बोलो माता महाराज्ञी की जय। नमो देव्यै महादेव्यै शिवाय नमः।
नम प्रकृत्यै भद्र